भ्रमराम्बाष्टकम् श्रीमातृस्तवः चाञ्चल्यारुणलोचनाञ्चितकृपां चन्द्रार्धचूडामणिं चारुस्मेरमुखां चराचरजगत्संरक्षणीं तत्पदां चञ्चच्चम्पकनासिकाग्रविलसन्मुक्तामणि रञ्जितां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कस्तूरी तिलकाञ्चितेन्दुविलसत्प्रोद्भासिपालस्थलीं कर्पूरद्रवमिश्रचूर्ण खदिरामोद्वल्लसद्वीटिकां लोलापाङ्गतरङ्गितैरधिक्रूपासारैर्लतानन्दिनीं श्रीशैलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमरालमन्दगमनां राजेव पत्रेक्षणां राजीव प्रभवादिदेवमकुटैः राजत्पदाम्भोरुहां राजीवायतपत्रमण्डितकुचां राजाधिराजेश्वरीं श्रीशैलस्थलवासिनीं भगवतीं मातरं भावये। षट्ताराङ्गणदीपिकां शिवसतीं षड्वैरिवर्गापहां षट्चक्रान्तरसंस्थितां वरसुधां षड्योगिनिवेष्टितां षट्चक्राङ्कितपादुकाञ्चितपदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनाथादृतपालितत्रिभुवनां श्रीचक्रसञ्चारिणीं कानासक्तमनोजयौवनसद् गन्धर्वकन्याधृतां दीनानामतिवेलभाग्यजननीं दिव्याम्बरालङ्कृतां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। लावण्यादिकभूषिताङ्गलतिकां लाक्षालसद्रागिणीं सेवायातसमस्तदेववनिता सीमन्तभूषान्वितां भावोल्लासवशीकृतप्रियतमां भण्डासुरच्छेदिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। धन्यां स्वविभावनीयचरितां धाराधरश्यामलां पुण्याराधनमोदिनीं सुमनसां मुक्तिप्रदानव्रतां कन्यापूजनसुप्रसन्नहृदयां काञ्चीलसन्मध्यमां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कर्पूरागरुकुङ्कुमाङ्कितकुचां कर्पूरवर्णस्थितां कृष्णोत्कृष्टसुकृष्टकर्मदहनां कामेश्वरीं कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजां गगनगां गान्धर्वगानप्रियां गम्भीरां गजगामिनीं गिरिसुतां गन्धाक्षतालङ्कृतां गङ्गागौतमगर्गसंमृतपदां गां गौतमीं गोमतीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपाद्यशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ भ्रमराष्टकं सम्पूर्णम्।